अभिवादये अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। संसदः विशेषसत्रस्य अद्य अन्तिमदिनं। लोकसभायां महिलारक्षणसम्बद्धस्य विधेयकस्य अनभ्युपगमनम् उद्दिश्य विपक्षः सततम् आक्षेप्यमाणः। अमितशाह अनुसारं सुदूरं यावत् गच्छेत् नारीशक्तेः अपमानपरः प्रसङ्गः एषः। निर्वाचनादिषु अपि सोढव्यः स्यात् महिलानाम् आक्रोशः। तमिलनाडु राज्ये निर्वाचनपरः प्रचारः चरमस्तरे। प्रधानमन्त्री नरेन्द्र मोदी अद्य कोयम्बटूर नगरे सम्बोधयेत् विशाल जनसभां। तत्र सायं कोडिसिया प्राङ्गणं स्यात् एतदर्थं सज्जम्। पश्चिमबंगाल राज्यगतं भावि निर्वाचनमालक्ष्य निर्वाचनायोगस्य महनीयं कार्यजातं। पञ्चसङ्ख्याकाः प्रखण्डस्तरीयाधिकारिणः अभवन् तत्र निलम्बिताः। सर्वान् विरुध्य विभागीयान्वेषणेन सह विधिगतायाः प्राथमिक्याः अङ्कनाय आदेशः। स्ट्रेट ऑफ होर्मुज इत्यत्र संघर्षः प्रवर्तमानः एव। ईरान देशेन व्यावसायिकपोतार्थं समुद्रमार्गः एषः उद्घाटितः। परं ट्रम्प इत्येतस्य अनुसारं सहमतिस्थापनं यावत् ईरान देशस्य पोतान् जलपोताश्रयान् च आलक्ष्य यथावत् भवेत् संयुक्तराज्य अमेरिकीयं सैन्यगतम् आवरणम्। अथ IPL इत्येतस्यां क्रिकेट क्रीडायाः प्रथितप्रतियोगितायाम् अद्य स्यात् स्पर्धाद्वयम्। बेंगलुरु दिल्ली दलयोः ततः हैदराबाद चेन्नई दलयोः मध्ये स्यात् स्पर्धा। साम्प्रतं वार्ताः विस्तृतीकृताः। तमिलनाडु राज्ये आगामिने विधानसभा निर्वाचनाय निर्वाचनप्रचारः शीर्षस्तरं भजते। तावत् तत्र प्रधानमन्त्री राज्यस्य जनतया समं तत्र संवादमपि साधयेत्। कोयम्बटूर नगरे तत्र विशाल जनसभा अनुष्ठिता भवेत्। सायंकाले कोडिसिया प्राङ्गणे प्रधानमन्त्री जनता सम्मुखं केन्द्रप्रशासनस्य उपलब्धिः अथ तमिलनाडु राज्यस्य विकासार्थं विहितानां प्रयासान् अपि प्रस्तुयात्। महिलारक्षणसम्बद्धं 31अधिकैकशततमं संविधानसंशोधन विधेयकं लोकसभायां नैव पारितम् अभवत्। तावत् केन्द्रीय गृहमन्त्री अमितशाह विपक्षेण कृतम् एतादृशं प्रतिकूलभावम् आलक्ष्य कठोर वाक्प्रहारम् अकरोत्। अमितशाहेन एक्स इत्याख्ये जनसञ्चारपटले अपि तत्र लिखितं यत् लोकसभायां प्रतिकूलं दृश्यम् अस्माभिः साक्षात्कृतम्। नारीशक्ति वन्दनाधिनियमाय आवश्यकं संविधान संशोधन विधेयकं कांग्रेस टीएमसी डीएमके समाजवादी पार्टी इत्येतैः दलैः न पारितीकृतम्। अधुना देशस्य महिलानां लोकसभायाम् अथ विधानसभासु प्रतिशतं 63% आरक्षणं यद्धि तासाम् अधिकारः आसीत् तत् न अधुना अवाप्तं स्यात्। लोकसभायां महिलारक्षण विधेयके वादविवादयुते चर्चाकाले स्थितिः प्रतिकूला दृष्टिङ्गता। शासनपक्षेण एतद् विधेयकम् एकसमूहानुसारेण ऐतिहासिकं कथितम्। अपरत्र विपक्षिदलपक्षतः सततं प्रशासनगतं प्रभावम् आश्रित्य प्रश्नाः समुत्थापिताः। यस्मात् कारणात् सदने कोलाहलाधिक्यं दृष्टिं गतम्। कांग्रेस दलस्य नेतुः अथ रायबरेली इत्यतः सांसदस्य राहुल गान्धेः द्वैतनागरिकता प्रकरणं पुनः सम्मुखम् आगतम्। एतस्मिन् नागरिकताप्रकरणे इलाहाबादोच्चन्यायालयस्य लखनऊ पीठिकया आरक्षिभ्यः निर्देशः प्रदत्तः यत् राहुल गान्धिं विरुध्य विधिगता प्राथमिकी अंकिता स्यात्। वस्तुतः एतत् प्रकरणं राहुल गान्धेः ब्रिटेन देशस्य नागरिकतया सम्बद्धम् अस्ति। भाजपेति दलस्य नेता विघ्नेश शिशिरः इलाहाबादोच्चन्यायालयस्य लखनऊ पीठिकायां याचिकां विधाय
अङ्गीकृतवान् आसीत् यत् राहुल गान्धिं विरुध्य विधिगता प्राथमिकी स्यात्, यतः ब्रिटेन देशीय नागरिकतां धारयितुम् असौ आरोपितः अस्ति। ध्यातव्यमस्ति यत् भारतीयविधेः अनुसारम् एकः जनः एकस्यैव देशस्य नागरिकतां धारयितुम् अर्हति। यदि कश्चित् द्वैधनागरिकता प्राप्यते तर्हि असौ देशस्य निर्वाचने कस्यापि पदस्य कृते अर्हः न भवति। तावत् ज्ञातव्यमेव अस्ति यत् लोकसभायां महिलारक्षणसम्बद्धेषु विधेयकेषु तत्र चर्चा जाता, यत्र राहुल गान्धी इत्येतस्य वक्तव्यं समाश्रित्य लोकसभायां कोलाहलाधिक्यम् अभवत्। लोकसभाध्यक्षः ओम बिर्ला इत्यसौ लोकसभायां प्रतिपक्षनेत्रे राहुल गान्धी इत्येतस्मै सदनस्य मर्यादा संस्थापनाय कठोरादेशं प्रदत्तवान्। असौ तत्र उक्तवान् यत् लोकसभायां भाषा मर्यादिता अथ संयमयुता भवेत् इति। मेरा सदन के सभी सदस्यों से आग्रह है, सब मान्य सदस्य, चाहे एक भी दल का सदस्य, वह भी सम्मानीय है। हमारी भाषा संयमित होनी चाहिए, मर्यादित होनी चाहिए, आचरणपूर्ण होनी चाहिए। राज्यसभायाः उपसभापतिः हरिवंश नारायण सिंहः अनारतं समानपदाय नाम उपसभापतिपदाय निर्वाचितः अभवत्। अवसरमेतमालक्ष्य उपसभापतिः हरिवंश नारायण सिंहः सदस्यैः प्रदत्ताय समर्थनाय स्वकृतज्ञतां प्रकटितवान्। एतेन साकमेव असौ पूर्णनिष्ठया समर्पणेन च स्वकर्तव्यानि निर्वोढुं स्वसङ्कल्पं पुनः सम्प्रकाशितवान्। आप सभी के लिए मेरे पास शब्द नहीं है अपने से एक सदस्य के लिए आभार व्यक्त करने का। कई लोगों ने जो भावना प्रधान चीजें कही, उनके प्रति उसी भावना, उसी सम्मान के साथ मैं अपना आदर व्यक्त करता हूं। आप सभी के समर्थन के लिए एक बार पुनः हृदय से आभार। आपके सहयोग का योग्य पात्र मैं सिद्ध हो सकूं जीवन में, यही प्रयास रहा है, आगे भी रहेगा। आप में से एक को तहे दिल से धन्यवाद। अनारतं तृतीयवारं राज्यसभायाः उपसभापतिपदवीं पुनः प्राप्तुं प्रधानमन्त्रिणा नरेन्द्रमोदिना हरिवंशसिंहस्य अभिनन्दनं कृतम्। राज्यसभायां स्वसम्बोधनक्रमे प्रधानमन्त्री न्यरूपयत् यत् हरिवंशवर्यस्य पुनः निर्वाचनं तस्य अनुभवस्य, सन्तुलितकार्यशैल्याः, सर्वान् योजयितुं क्षमतायाः च स्वीकृतिः अस्ति इति। भाजपा इत्येतद्दलीयः राष्ट्रीय अध्यक्षः नितिन नवीनः हरिवंश नारायण सिंहाय राज्यसभायां सततं तृतीयवारं यावत् उपसभापतिपदस्य दायित्वम् आश्रित्य वर्धापनानि शुभकामनाश्च प्रदत्तवान्। असौ एक्स इत्याख्ये जनसञ्चारपटले अलिखत् यत् राज्यसभायां श्री हरिवंश नारायण सिंहस्य उपसभापतिपदे निरन्तरं तृतीयवारं निर्विरोधपरं चयनं सदनस्य गहनविश्वासस्य प्रतीकभूतमस्ति। संवादसन्तुलन मर्यादाभिः साकं सदनस्य सञ्चालनं तस्य कार्यशैल्याः विशेषाभिज्ञापनाय अलम्। माननीयेन प्रधानमन्त्रिणा श्री नरेन्द्रमोदिना व्यक्तः विश्वासः, तस्य अनुभवः च सर्वस्वीकार्यनेतृत्वदिशा तस्याः प्राबल्यं ख्यापयति। तावदेतस्मै महत्त्वपूर्णदायित्वाय तस्मै हार्दाः शुभाशयाः। विदेश मन्त्रालयस्य अतिरिक्त सचिवः असीम आर महाजन इत्यसौ संसूचितवान् यत् पश्चिमैशिया क्षेत्रे अस्माकं सातत्येन दृष्टिः अस्ति। असौ अकथयत् यत् भिन्नक्षेत्रेषु अवरुद्धानां भारतीयानां प्रत्यावर्तनपराः प्रयासाः अस्माभिः विधीयमानाः इति। Around 10,38,000 passengers have travelled from the region to India. Airlines continue to operate limited non-scheduled commercial flights based on operational and safety considerations between UAE and India. Around 100 flights are expected to operate from UAE to India today. Flights are operating from various airports in Saudi Arabia and Oman to different destinations in India. With the Qatar airspace partially open, Qatar Airways is expected to operate around 10 flights today to India. पश्चिम बंगाल राज्यगतं भावि निर्वाचनम् आलक्ष्य निर्वाचनायोगस्य महनीयं कार्यजातम् अवलोकितं गतम्। तावत् पश्चिम बंगाल राज्यस्य पञ्चसङ्ख्याकाः प्रखण्डस्तरीयाधिकारिणः ये निर्वाचने तावत् कार्यरताः भविष्यन्ति ते साम्प्रतं निलम्बिताः भवन्। सर्वान् विरुध्य विभागीयान्वेषणेन सह विधिगतायाः प्राथमिक्याः अङ्कनाय तावत् निर्वाचनायोगेन आदेशः अपि युगपत् तत्र प्रदत्तः।
ऐषमः पश्चिमबङ्गाल विधानसभा निर्वाचनार्थं भाजपा इत्येतद्दलपक्षतः प्रत्याशिनी अग्निमित्रा पॉल इत्यसौ ह्यः आसनसोलनगरे प्रचारम् अकरोत्। प्रचाराभियानक्रमे असौ जनान् सम्मिल्य तेषां समर्थनं याचितवती अथ सहैव साम्प्रतिकराज्यप्रशासनं प्रहृतवती। तया उक्तं यत् जनाः पूर्वं ममता बनर्जी इत्येतस्यां विश्वसन्ति स्म, परन्तु 15 वर्षेषु जलगृह मार्गवृत्ति महिलास्थित्यादिविषयेषु न कश्चन परिष्कारः अभवत्। जनानाम् अपेक्षा यथा पूर्णा स्यात् तदर्थं परिवर्तनं तु अनिवार्यमेव। अतः एतस्मिन् क्रमे भाजपा इति दलं राज्यस्य विकासं सुशासनं च सुनिश्चितं विधातुं सर्वथा सिद्धम् इति तस्याः वक्तव्यविशेषः। लोगों का बहुत भरोसा था, लेकिन ममता बनर्जी धोखा दे दिए। 15 साल ना पानी, ना घर, ना रास्ता, ना नौकरी, ना आईन श्रृंखला, ना महिला का सम्मान, कुछ नहीं मिला। कांग्रेस नहीं करके दिया, सीपीएम नहीं करके दिया, तृणमूल भी नहीं करके दिया। बीजेपी करेंगे, हम लोग करेंगे। आसनसोल दक्षिण और बंगाल के लोग परिवर्तन चाह रहे हैं। स्ट्रेट ऑफ होर्मुज इत्यत्र तावत् संघर्षः प्रवर्तमानः एव दृश्यमानः। ईरानदेशेन तावदेतन्मध्ये व्यावसायिकपोतार्थं समुद्रमार्गः एषः उद्घाटितः अस्ति। परं संयुक्तराज्यामेरिकीयस्य राष्ट्रपतेः ट्रम्प इत्येतस्य अनुसारं सहमतिस्थापनं यावत् ईरानदेशस्य पोतान् जलपोताश्रयान् च आलक्ष्य यथावत् संयुक्तराज्यामेरिकीयं सैन्यगतम् आवरणं सन्तिष्ठेत। साम्प्रतं क्रीडावार्ता। IPL इत्येतस्यां क्रिकेट् क्रीडायाः प्रथितप्रतियोगितायाम् अद्य स्पर्धाद्वयं स्यात्। तावत् सर्वादौ बेङ्गलूरु दिल्लीदलयोः मध्ये स्पर्धा भवेत्। तदनन्तरं हैदराबाद चेन्नईदलयोः मध्ये तावत् रात्रौ स्पर्धा जायेत। प्रियाः वार्तावली वीक्षकाः, संस्कृतजगता सम्बद्धः वार्तावली इति कार्यक्रमः अद्य सायं 7:30 DD न्यूज़ वाहिन्याम् अर्थात् अत्रैव प्रसारितः स्यात्। एतस्य कार्यक्रमस्य पुनः प्रसारणं भवन्तः श्वः अर्थात् रविवासरे प्रातः 7 द्रष्टुमर्हन्ति। पश्यन्तु तावत् कार्यक्रमेण सम्बद्धम् एतत् साम्प्रतिकं प्रचारचलचित्रम्। कृषिकृतामिव सनेर पंथा सनेर कंथा सनेर पर्वत मस्तके सनेर विद्या सनेर वित्ते पंचोहतानी सने सने। धैर्य जो है वो सभी कार्यों का एक स्रोत है, और आप जब धैर्य से कार्य करते हैं तो मूर्तिकला के अंदर भी सफलता पा सकते हैं। ये मैंने पिछले 3 दशकों में सीखा है। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।